हेलो दोस्तों, मैं हूं आचार्य पंकज कुमार वर्मा अपने यूट्यूब चैनल पी कुमार एस्ट्रोलॉजी में। मैं आज आपके लिए लेकर आया हूं श्री बटुक भैरव ब्रह्म कवचम। अथ कवच। श्री गणेशाय नमः। श्री उमा महेश्वराभ्यं नमः। श्री गुरुभ्ये नमः। श्री भैरवाय नमः। श्री देव्यो उवाच। भगवन् सर्वसर्ववेत्ता त्वयं देवानां प्रतिदायकं भैरवं कवचं ब्रूहि। यदि चास्ति कृपा मयि प्राणत्यागं करिष्यामि, यदि नो कथयिष्यसि सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वचा श्रुत्वा प्रहस्यति स्वयं प्रभुः। उवाच वचनं तत्र देवदेवो महेश्वरः। ईश्वर उवाच। बटुकं कवचं दिव्यं शृणु मत्प्राणपल्लवे। चण्डिका तन्त्रसर्वस्वं बटुकस्य विशेषता। तत्र मन्त्राद्यक्षरं तु वासुदेवस्वरूपकं। शङ्खवाणदेवो ब्रह्मा बटुकश्चन्द्रशेखरा। आपुत्तारणो देवो भैरवा परिकीर्तता। पृच्छामि समासेन चतुर्वर्गप्रसिद्ध्ये। प्रणवा कामदं विद्या लज्जा बीजं च सिद्धदम्। बटुकायेति विज्ञेयं महापातकनाशनम्। अपुत्थानोऽयति त्वपत्थारणम्। नृणां करुत्वयं महेशानि मोहने परिकीर्तितं। बटुकाय महेशानि स्तम्भने प्रकीर्तितं। लज्जाबीजं तथा विद्यानुमुक्तिदं प्रकीर्तितं। द्वाविंशत्यक्षरो मन्त्रा क्रमेण जगदीश्वरी। ओम ह्रीं बटुकाय अपुत्थारणाय कुरकुर बटुकाय ह्रीं। इसका जप कवच से पहले और बाद में 11-11 या 21 बार करें। ओम अस्य श्री बटुक भैरव ब्रह्म कवचस्य भैरव ऋषि अनुष्टुप छंदा। श्री बटुक भैरवो देवता मम श्री बटुक भैरव प्रसाद सिद्धार्थे जपे विनियोग। अथ पाठा। ओम पातु नित्यं शिरसि पातु ह्रीं कंठदेशके बटुकाय पातु नाभो। चापुत्थारणाय च कृत्यं लिंगमूले। त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं। बाह्योर्गलमेव च षडङ्गसहितो देव्यो नित्यं। रक्षतु भैरवा ह्रीं बटुकाय सततं सर्वांगं मम सर्वदा। ओम ह्रीं पादो महाकाला पातु वीरासनो हृदये। ह्रीं कालशिरा पातु कंठदेशे तु भैरवा। गणराट पातु जीवा यमष्टाभिशक्त्याभिषहे। ओम ह्रीं दंडपाणि रुगाः मूले भैरवी सहित सास्तता। ओम ह्रीं विश्वनाथा सदा पातु सर्वांगं मम सर्वदा। ओम ह्रीं अन्नपूर्णा सदा पातु चासो रक्षच्चण्डिका। असितांगशिरा पातु ललाटं रुरुभैरवा। ह्रीं चण्डभैरवा पातु वक्त्रं कण्ठश्रीक्रोधभैरवा। उन्मत्तभैरवा पातु हृदयं मम सर्वदा। ओम ह्रीं नाभिदेशे कपाली चालिंगे भीषणभैरवा। संहारभैरवा पातु मूलाधारं च सर्वदा। ओम ह्रीं बाहुयुग्मं सदा रक्षतु भैरवो मम केवलम्। हंसबीजं पातु हृदये सोऽहं रक्षतु पादयो। ओम ह्रीं प्राणपानो समानं च सदानं व्यानमेव च रक्षतु द्वारमूले च दशदिक्षु समान्तता। ओम ह्रीं प्रणवं पातु सर्वांगं लज्जाबीजं महाभये।
इति श्री ब्रह्म कवचम भैरवस्य प्रकीर्तता चतुर्वर्गप्रदं नित्यं स्वयंदेव प्रकाशितं चतुर्वर्गफलप्रदं च पठेच्छृणु या नित्यं धारयति कवचोत्तमं सदानन्दमयो भूत्वा लभते परं पदं या इदं कवचं देवी चिन्तयन्ये उन्मुखोदितं कोटिजन्मार्जितं पापं तस्य नश्यत् तत्क्षणाति जलमध्ये अग्निमध्ये वा दुर्ग्रहे शत्रुसङ्कटे कवचस्य स्मरणा देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं पूजय दधि कामतुल्यस्तु नारायणीं रिपुणं च यमोपमा तस्य पदाम्बु जदान्दं राज्ञां मुकुटभूषणं तस्य भूतिं त्रिलोकीमेव कुबेरापि तिरस्कृता यस्य विज्ञानमात्रेण मन्त्रसिद्ध्यानि संशया इदं कवचं ज्ञात्वा यो जपेदुटुको वटुकं नरा न च प्रोन्नप्रोति फलं तस्य परं नरकमाप्नुयात् मन्वान्तरयन्त्रियं स्थित्वा त्रियगियोनिषु जायते या लोके महारोगी दरिद्रेणातिपीडिता शत्रूणां वशगो भूत्वा करपात्री भवे जडा देव्यं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पाण्यरहितावयालं पटुका भक्तिरतया च यो परायागे प्रदाता वे तस्य स्यादति सत्वरम् आयुर्विद्या यशो धर्मं बलं चैव न संशया इति ते कथितं देवी गोपिन्ये यं स्वयोनितम् इति श्रीरुद्रयामलोक्तं श्रीबटुकभैरवब्रह्मकवचं सम्पूर्णम्।